नमस्कारः। शास्त्रा महाविद्यालयेन सञ्चाल्यमाने MA संस्कृतम् ऑनलाइन इति कार्यक्रमे समाविष्टेभ्यः सर्वेभ्यः भवद्भ्यः अहं हार्दं मम स्वागतं व्याहरामि। कुमारसम्भवपाठः चलति। अयञ्च पाठः यूनिट 1 मध्ये प्रथमवर्षे प्रथमपत्रे प्रोस् पोयट्री ड्रामा इत्यत्र वर्तते। तत्र काव्यं पठतां युष्माकं सर्वेषां कुमारसम्भवकाव्यस्य रसास्वादनकर्मणि अहं स्वागतं व्याहरामि। एतावत्पर्यन्तम् 21तमः श्लोकः समाप्तः। नाम 31 श्लोकाः व्याख्याताः भवन्ति। अधुना वयं 32तमस्य श्लोकस्य व्याख्याने प्रविष्टाः स्मः। श्लोकः तु एवं वर्तते। चूताङ्कुरास्वाद कषायकण्ठः पुंस्कोकिलो यन्मधुरं चिकूज मनस्विनी मानविघातदक्षं तदेव जातं वचनं स्मरस्य। चूताङ्कुरास्वाद कषायकण्ठः पुंस्कोकिलो यन्मधुरं चिकूज मनस्विनी मानविघातदक्षं तदेव जातं वचनं स्मरस्य इति श्लोकः। परमेश्वरः तु वने तपः चरति। स्थाण्वाश्रमे सः उपविश्य वने तपश्चरति। परमेश्वरस्य व्रतभङ्गं तपोभङ्गं कृत्वा पार्वत्या सह तस्य विवाहः कारणीयः इति अभिप्रायेण इन्द्रेण प्रेरितः सन् मन्मथः स्वसख्या वसन्तेन सह वनं प्रविष्टः। यस्मिन् वने परमेश्वरः तपश्चरति तस्मिन् वने सः प्रविष्टः भवति। यदा तौ द्वौ वनं प्रविशतः तदा अनृतावपि वसंत ऋतोः समागमः दृष्टः। यद्यपि अयं कालः तु वसंत ऋतुः नास्ति, अन्यः कश्चन कालः। अकाले प्रविष्टोपि यदा मधुः तत्र प्रविष्टवान्, नाम मधुः नाम वसन्तः, चैत्रमासः वसंत ऋतोः आरम्भः। यदा मधुना सह मन्मथः प्रविष्टवान् तदा अकाले अपि तत्र वसंत ऋतोः प्रभावः वने सर्वत्र दृश्यते इति वदन् कालिदासः अस्मिन् श्लोके अपि वसंत ऋतोः प्रभावमेव वर्णयति। वने कीदृशः व्यवहारः आसीत्। वने वसतां द्विपदां चतुष्पदां खगानाम् इति समग्रजीविनां व्यवहारः कथं भवति इति व्यावृण्वन् वदति इमं श्लोकं। चूताङ्कुरास्वाद कषायकण्ठः पुंस्कोकिलो यन्मधुरं चिकूज मनस्विनी मानविघातदक्षं तदेव जातं वचनं स्मरस्य। पदच्छेदः कः? चूताङ्कुरास्वाद कषायकण्ठः पुंस्कोकिलः यत् मधुरं चुकूज मनस्विनी मानविघातदक्षं तत् एव जातं वचनं स्मरस्य इति पदच्छेदः। अन्वयः कथं? चूताङ्कुरास्वाद कषायकण्ठः पुंस्कोकिलः मधुरं चुकूज। अस्मिन् सन्दर्भे यदा सः मन्मथः वनं प्रविष्टः तदा सर्वत्र वने वातावरणम् अत्यन्तं मधुमासस्य यथा भवति तथा परिवृत्तम् इति कारणेन तत्र मधु वसंत ऋतोः प्रभावेण पुंस्कोकिलः मधुरं चिकूज इति यत् तत् एव मनस्विनी मानविघातदक्षं स्मरस्य मन्मथस्य वचनं जातम्। मन्मथः यदा प्रविष्टः भवति, यदा राजा यत्र कुत्रचित् प्रविशति तदा सर्वत्रापि डिण्डिमघोषः क्रियते। डम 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 इदना सकलपेरुकुं सर्वविपदि यादिनिल् अनेन सर्वेभ्यः इदं तत्र किम् अस्माभिः उच्यते ज्ञाप्यते यत् राजाधिराज राजमार्ताण्ड राजकुलोत्तुङ्ग इत्यादि इत्यादि बिरुदावलिं पठित्वा पराक् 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 इति वदन्ति खलु। महाराजः यत्र कुत्रचित् प्रविशति चेत् तत्र तस्य सहचराः सर्वेपि एवम् उच्चैः घोषं कुर्वन्ति। जनानां तत्र अवधानं महाराजं प्रति ते आकर्षन्ति। तेन सर्वेपि राजानं दृष्ट्वा नमस्कारान् वदन्ति, तेन सन्तोषम् अनुभवन्ति इत्यादि लोके भवति खलु।
मन्मथः कामदेवः कामराजः सर्वेषां मनसि कामोत्पादने स एव प्रभुः समर्थः तादृशस्य मन्मथस्य प्रवेशनकाले स्वयं तत्र पक्षिणः अपि मधुरं यत् कूजन्ति तत् कूजनमेव मन्मथस्य आगमनसूचकं वचनं जातं स्मरस्य वचनं नाम नौ हियर आई हैव कम I let you all know that I have arrived here. Please look at me. इति मन्मथः वदतीव तत् जातम् इति श्लोकस्य तात्पर्यं. छूताङ्कुरास्वादकषायकण्ठः पुंस्कोकिलः मधुरं चुकूज इति यत् तद् एव मनस्विनीमानविघातदक्षं स्मरस्य वचनं जातं. कः अर्थः? चूताङ्कुरास्वादकषायकण्ठः. चूतं नाम माम्बु, चूतः नाम मैंगो, तस्य अंकुरः चूत नाम रसालवृक्षस्य अंकुरः यः भवति नाम वृक्षे यदा सीसन् नाम मैंगोस्य वसन्त ऋतोः आरम्भः भवति तदा एव सर्वत्रापि पुष्पोद्गमः भवति. प्रथमं पुष्पस्य उद्गमः, पुष्पमेव अनन्तरं अपक्वफलरूपेण कायि रूपेण परिवर्तते, तदनन्तरं तदेव पळं रूपेण फलरूपेण परिवर्तते कालान्तरे. नाम प्रथमं पू, अनन्तरम् इलै, अनन्तरं काय्, अनन्तरं कनि इत्येवं रूपेण खलु परिणामः भवति. अतः अंकुरावस्थायां चूताङ्कुरस्य आस्वादनेन एते कोकिलाः वने वृक्षे सर्वेषु वृक्षेषु ये कोकिलाः उपविष्टाः तेषु कश्चन कोकिलः किं कृतवान्? पुंकोकिलः, पुमान् वा पुंस्कोकिलः यः भवति तस्य सामान्यतः पुरुषाणां ध्वनिः कथं भवति? पुरुषाणां ध्वनिः अत्यन्तं खरः भवति, महिलानां ध्वनिः अत्यन्तं मृदुः भवति न वा? सामान्यतः लोके महिलानां ध्वनिः अत्यन्तं ललिततया साधुतया मृदुतया भवति. पुरुषाणां कण्ठः तु किञ्चित् खरः, खरध्वनिः श्रूयते, करकर भवति खलु. अतः एव पुरुषाणां पुंस्कोकिलः सः कथं कूजति? चूतस्य अंकुरं यद् भवति तस्य आस्वादनेन तस्य कण्ठः कषायीकृतः इति कुर्मः खलु. तथा कषायीभूतः कण्ठः जातः. तस्य कषायरस आस्वादनेन यथा भवति तथा तस्य कण्ठः जातः. नाम इतः परं कषायकण्ठेन उच्चार्यमाणः स्वरः अत्यन्तं सन्नः भवति, अत्यन्तं स्वीट् भवति, रसः रसाकुलः भवति, अत्यन्तं सुमधुरस्वरः भवति. अतः चूताङ्कुरास्वादकषायकण्ठः पुंस्कोकिलः चूतस्य अंकुरम् आस्वाद्य पुंस्कोकिलः सः मधुरं चकूज. तर्हि कोकिलस्य ध्वनिः सामान्यतः एव मधुरः भवति, परं चूताङ्कुरस्य आस्वादनेन कषायीकृतकण्ठतया यदि पुंस्कोकिलः कूजति तर्हि तस्य ध्वनिः कथं भवति? अवश्यं मधुरः एव भवितुमर्हति. अतः पुंस्कोकिलः मधुरं चुकूज. कथं मधुरं तद्यासीत् मधुरं तत् चुकूज इति चेत् चूताङ्कुरस्य आस्वादनेन कषायकण्ठं प्राप्य तेन सह मधुरं चुकूज इति यत् इति कार्यम् इति यत् जातं तदेव तत् चुकूजनम् एव मनस्विनी मानविघातदक्षं. मनस्विन्यः याः भवन्ति पतिव्रताः स्त्रियः भवन्ति तासामपि मानविघातदक्षं. तासां यः मानः भवति पतिव्रता धर्मम् अनुचरामि, अहम् अत्यन्तं पतिव्रता भवामि इति अत्यन्तं सा गर्विता भवति खलु. तस्याः गर्वस्य विघाते नाशने दक्षः समर्थः भवति. कः समर्थः भवति? वचनं समर्थं भवति. अतः वचनस्य विशेषणत्वात् नपुंसकलिङ्गे मनस्विनी मानविघातदक्षं. मनस्विनीनां मानविघाते दक्षं भवति यत् तत् किमस्ति? अत्र स्मरस्य मन्मथस्य वचनं जातम् इत्यर्थः भवति. चूताङ्कुरास्वादकषायकण्ठः कथम् अत्र विग्रहवाक्यं भवति इति चेत् चूतस्य अंकुरः चूताङ्कुरः
अनन्तरं चूताङ्कुराणाम् आस्वादनं चूताङ्कुरास्वादनं चूताङ्कुरास्वादेन कषायीकृतः कण्ठः यस्य सः चूताङ्कुरास्वाद कषायकण्ठः रामशब्दः इव भवति। अनन्तरं पुंस्कोकिलः पुमांश्चासौ कोकिलश्च पुंस्कोकिलः इति कर्मधारयसमासः। अनन्तरं अयमपि अकारान्तः पुल्लिङ्गः। मनस्विनीनां मानः मनस्विनी मानः मनस्विनी मानस्य विघाते दक्षं मनस्विनी मान विघात दक्षं तदेव स्मरस्य वचनम्। अतः एवम् अत्र त्रीणि समस्तपदानि भवन्ति। चूताङ्करास्वादकषायकण्ठः पुंस्कोकिलः मनस्विनी मान विघात दक्षम् इति त्रीणि समस्तपदानि भवन्ति। त्रयाणामपि विग्रहवाक्यं वयम् अधुना दृष्टवन्तः। तर्हि चूताङ्कुरास्वादकषायकण्ठः इति रामशब्दवत् पुंस्कोकिलः इति पुं इति शब्दात् कोकिलशब्दे सम्पुङ्कानां सोवक्तव्यः इत्यनेन सकारः भवति मकारस्य स्थाने। तत् व्याकरणे अध्ययनकाले वयं तत्सर्वं पठामः। अत्र पुंस् इत्यत्र कथं सकारः प्राप्तः इति चेत् सम्पुङ्कानां सोवक्तव्यः इति वार्तिकेन तत्र रेफस्य स्थाने विसर्गः विसर्गस्य स्थाने सकारः प्राप्तः इति तद्वयम् अनन्तरं पठामः। परमयं पुल्लिङ्गशब्दः यत् यत् मधुरं चुकोज इति तत् तदेव जातं वचनं स्मरस्य। अतः यत् तत् इत्येतत् कञ्जङ्क्षन् भवति अतः अव्ययं। मधुरं मधुरे मधुराणि चुकूज इत्येतत् चुकूज धातोः लिटि चुकूज चुकूजतुः चुकूजुः नाम प्रथमपुरुष एकवचनं भवति। मनस्विनी मान विघात दक्षम् इत्येतत् वचनस्य विशेषणम् अतः नपुंसकलिङ्गम्। अतः मनस्विनी मान विघात दक्षम् इति अकारान्त नपुंसकलिङ्गशब्दः ज्ञानशब्दवत् भवति। तत् यदेव एव अव्ययं जातं जाते जातानि वचनं वचने वचनानि स्मरस्य स्मरः स्मरस्य रामस्य इव स्मरस्य इति एतत् एवं सम्पद्यते। पश्यन्तु व्याख्यानं पठामः। चूताङ्कुरास्वादकषायकण्ठः चूताङ्कुराणाम् आस्वादेन कषायकण्ठो रक्तकण्ठः अत्यन्तं रक्तिमां प्राप्तवान् अयं कण्ठः रक्तकण्ठः। स्वरभावपथे रक्ते कषायः इति कोशः अपि भवति केशवकोशः। पुमांश्चासौ कोकिलश्च पुंस्कोकिलः पुंग्रहणं प्रागल्भ्यद्योतनार्थं प्रागल्भ्यं नाम अत्यन्तं सन्नशब्देन सौन्दु भवति इति। इतः स्त्री कोकिलः वदति चेत् कोकिला वदति चेत् तत्र माधुर्यं भवति गाम्भीर्यं कदाचित् न भवति। अतः पुंस्कोकिला इत्यनेन तत्र प्रागल्भ्यं नाम एतत् नाम गाम्भीर्यम् इत्यर्थः गाम्भीर्यस्य द्योतनार्थं मधुरं च कूज इति यत् तत् कूजनमेव मनस्विनी मानविघात दक्षं मनस्विनीनां पतिव्रतानां मानविघाते नाम स्वाभिमानविघाते पतिव्रता भवामि इति अभिमानविघाते अविघात रोषनिरासे दक्षं दक्षं नाम समर्थं स्मरस्य वचनं मानं त्यजत तत् त्यजत इति आज्ञावचनं जातं। ये मनस्विन्यः कृपया मानं त्यजत इति आज्ञावचनं मन्मथस्य मनस्विनीनां विषये या आज्ञा तादृशस्य आज्ञा तादृशम् आज्ञावचनम् एतत् सञ्जातम्। अतः कोकिलकूजितश्रवणानन्तरं स्मरेण आज्ञप्ताः स्मरज्ञप्ताः इव मानं जहुः। स्मरेण आज्ञप्ताः अपि इमे नव मनस्विन्यः मानं जहुः मानं त्यक्तवत्यः नाम काम उपभोगार्थं ते सर्वे ताः सर्वाः अपि इदानीं सन्नद्धाः भवन्ति इति। इवन् दि किन्नरस्त्रियः अप्सरसः गन्धर्वाः किन्नरः किंपुरुषाः सर्वेपि इदानीं वसन्त ऋतोः प्रभावेण स्वस्य कळत्रं यदस्ति पत्नी या भवति जोडी यदस्ति तेन सह सङ्गन्तुम् इदानीं सर्वेपि प्रवृत्ताः भवन्ति इत्यर्थः। वाट् स्ट्रैन् आफ् म्यूसिक् वास् वाब्ड् औट् by the male cuckoo whose neck was red or whose voice was impassioned by his feasting on the mango sprouts become the mandate of Smara, competent to break down the pride of high-minded dames. Anantara
हिमव्यपायात् विशदाधराणाम् आपाण्डरीभूतमुखच्छवीनां स्वेदोद्गमः किं पुरुषाङ्गनानां चक्रे पदं पत्रविशेषकेषु हिमव्यपायात् विशदाधराणाम् आपाण्डरीभूतमुखच्छवीनां स्वेदोद्गमः किं पुरुषाङ्गनानां चक्रे पदं पत्रविशेषकेषु हिमव्यपायात् विशदाधराणाम् आपाण्डरीभूतमुखच्छवीनां स्वेदोद्गमः किं पुरुषाङ्गनानां चक्रे पदं पत्रविशेषकेषु इति पदच्छेदः। अन्वयः हिमव्यपायात् विशदाधराणाम् आपाण्डरीभूतमुखच्छवीनां किं पुरुषाङ्गनानां पत्रविशेषकेषु स्वेदोद्गमः पदं चक्रे। इदानीं वसंत ऋतुः प्रविष्टः, अतः शिशिर ऋतुः गतः। यद्यपि शिशिर ऋतौ एव इमे सर्वेपि नाम मन्मथः वसन्तः सर्वेपि प्रविष्टाः, परन्तु यदा वसंत ऋतुः प्रविशति तदनन्तरं शिशिर ऋतुः तत्र स्थातुं नार्हति। अतः शिशिर ऋतौ यः हिमः भवति सः हिमः इदानीं नास्ति। हिमस्य व्यपायात् अपगमनात् विशदाधराणां नाम अधराणि किंपुरुषाणाम् अङ्गनाः। किंपुरुषाः देवकुले एव ते भवन्ति, परन्तु किञ्चित् निकृष्टाः भवन्ति। कैडर मध्ये, डेसिग्नेशन् मध्ये, पोसिशन् मध्ये, स्टेटस् मध्ये ते किञ्चित् अधः तिष्ठन्ति किंपुरुषाः। अतः किंपुरुषाङ्गनानां विशदाधराणाम् इदानीं हिमकाले सर्वत्रापि स्फोटः भवति न वा? अतः एव ते किं कुर्वन्ति, व्यासलैन् इत्यादि धरन्ति, येन उष्णकारणेन अधराणि विस्फुटितानि न भवेयुः इति। परन्तु इदानीं हिमव्यपायात् रोगरहितं जातं तेषाम् अधरम्। अतः विशदाधराणाम् आपाण्डरीभूतमुखच्छवीनाम्, पाण्डरं नाम रेड्डिश्, ईषत् रेड् कलर् प्राप्त मुखच्छवीनां, मुखस्य छविः कान्तिः किञ्चिदिव रक्तवर्णतां प्राप्तं। तादृशीनां किंपुरुषाङ्गनानां पत्रविशेषकेषु, तत्र सर्वत्रापि शरीरे पत्रविशेषकानि यानि लिप्तानि भवन्ति तत्र सर्वत्रापि स्वेदोद्गमः, उष्णस्य कारणेन स्वेदस्य उद्गमः उत्पत्तिः पदं चक्रे। नाम अत्र किञ्चिदिव कुளிर्चि नास्ति, इदानीं चिल्नेस् नास्ति, लैट् हीट् इदानीं सर्वत्रापि जायते। बॉडी शुड बी हीटेड एनफ टू इंडल्ज इन सेक्सुअल प्लेजर्स इति इंडिकेट करोति कविः अत्र। अतः हिमव्यपायात् विशदाधराणाम् आपाण्डरीभूतमुखच्छवीनां किंपुरुषाङ्गनानां पत्रविशेषकेषु स्वेदोद्गमः पदं चक्रे इति चेत् तेषां पत्रविशेषकेषु शरीरे सर्वत्रापि लिप्तेषु पत्रेषु इदानीं स्वेदोद्गमः bubbles of sweat started coming out of their body to indicate the heat, the situation, the season that could generate इत्यर्थः। अतः पश्यन्तु, हिमेति हिमव्यपायात्, हिमस्य निहारस्य व्यपायात् अपगमात्, कुளிர்ச்சி நீங்கியதால் பனிப்பொழிவு, snowfall is no more that. अतः हिमस्य व्यपायात्, since the removal, since the withdrawal of the snowy this thing, अपगमात् विशदाधराणां, विशदाः नीरुजाः, इदानीं स्फोटरूपः रोगः नास्ति, नीरुजाः अधरः ओष्ठाः यासाम्। अतः तादृशानां आपाण्डरीभूतमुखच्छवीनां कुङ्कुमपरिहारात् इत्यर्थः। कुङ्कुमं नास्ति, अथापि पाण्डरीभूत, अत्र पाण्डरशब्दः वेळुप् नाम मुखे कुङ्कुमं नास्ति, கொஞ்சம் வெளுத்து போச்சு, अनिमिक् भवन्ति चेत् यथा भवति तथा। अनिमिक् जनानां तत्र वैटिश् भवति खलु, तादृशं तेषाम् आपाण्डरीभूतमुखच्छवीनां, पाण्डरशब्दस्य
रेड् इत्यर्थः नास्ति, वैट् इत्यर्थः। लोहितशब्दस्य रेड्, पाण्डर इत्यस्य वैट् इत्यर्थः। अतः आपाण्डरीभूत किञ्चित् श्वेतीभूत मुखच्छविनां मुखकान्तीनां कुङ्कुमपरिहारात् कुङ्कुमस्य अभावे रक्तिमायाः अपगमे श्वेततायाः उद्गमः नाम आगमः जातः। सर्वत्रापि वैटिश् कान्तिः दृश्यते तासां किंपुरुषाङ्गनानां मुखे। किंपुरुषाङ्गनानां पत्रविशेषकेषु पत्ररचनासु सर्वत्रापि शरीरे लिप्तासु पत्ररचनासु स्वेदोद्गमः वियर्வை துளிகள் முளைத்தன. In Tamil we say it beautifully. வியர்வை துளிகள் கிளைத்தன முளைத்தன. तद् वेदोद्गमः पदं चक्रे। घर्मोदयात् उष्णस्य उदयात् स्वेदस्य उदयः अभूत् इत्यर्थः। विशदाधरत्वं मधुचिष्टराहित्यात्। मधुचिष्टं नाम वैक्स्, तत् न भवति इदानीम्। अतः विशदानि जातानि ओष्ठानि। हेमन्तेषु नार्यः बिम्बोष्ठेषु हेमन्त ऋतुल अदावद् इन् कोल्ड सीजन the women will apply madhu chishtam in their this thing, Vaseline or something called उदर तडवीपल्य हेमंतेषु नार्यः बिम्बोष्ठेषु मधु चिष्टं शीतभयात् ददति। शीतेन तत्र ओष्ठानि स्फुटितानि भवेयुः। तत् तस्य निरासनार्थं तस्य निरोधार्थं ओष्ठस्य संरक्षणार्थं महिलाः किं कुर्वन्ति, मधुचिष्टं व्यासलैन् इति कुर्वन्तु, तत् ते सर्वत्रापि धारयन्ति, येन तत्र स्फुटितता न भवति इत्यर्थः। Perspiration made its appearance of the ornamental paintings on the persons of the Kinnara ladies, the complexion of whose aces was slightly yellow and whose lips looked bright. Yellow, white, something in the middle. Not being smeared with wax or after Mallinatha Vyakyanam were free from pain owing to the passing away of wintry season. Nava? Tarhi हिमव्यपायात् हिमस्य व्यपायः हिमव्यपायः तस्मात् हिमव्यपायात्। अनन्तरं विशदाः नीरुजाः ओष्ठाः यासां तासां विशदाधराणाम्। अनन्तरं आ इति ईषदर्थे अपाण्डरं पाण्डरं सम्पन्नम् इति पाण्डरीभूतम्। अनन्तरं मुखस्य छविः मुखच्छविः आपाण्डरीभूता मुखच्छविः यासां तासां नाम आपाण्डरीभूत मुखच्छवीनाम्। अपो आपाण्डरीभूत मुखच्छविः इति प्रथमपुरुष एकवचनं, सारी प्रथमा विभक्ति एकवचनं, तस्य षष्ठी विभक्ति बहुवचने आपाण्डरीभूत मुखच्छवीनाम्। आपाण्डरीभूत मुखच्छवि शब्दः इकारान्तः स्त्रीलिङ्गः, षष्ठी बहुवचनान्तः। एवं किं पुरुषाणां हिम विशदाधराणां विशदाः अधराः ओष्ठाः यासां तासां विशदाधराणां, तर्हि विशदाधरा आकारान्त स्त्रीलिङ्गः, तासां विशदाधरा विशदाधरा विशदाधरे विशदाधराः आकारान्त स्त्रीलिङ्गः, षष्ठी बहुवचनान्तः विशदाधराणाम् इति। आपाण्डरीभूत मुखच्छवीनाम् अपि मुखच्छवि शब्दः इकारान्त स्त्रीलिङ्गः, षष्ठी बहुवचनान्तः। स्वेदस्य उद्गमः स्वेदोद्गमः अकारान्तः पुल्लिङ्गः रामशब्दवत्। किं पुरुषाश्च ताः अङ्गनाः अथवा किं पुरुषाणाम् अङ्गनाः किं पुरुषाङ्गनाः, सत्यं किं पुरुषाणाम् अङ्गनाः स्त्रियः किं पुरुषाङ्गनाः इति षष्ठी तत्पुरुषसमासः एव। अनन्तरं किं पुरुषाङ्गना शब्दस्य षष्ठी बहुवचनं किं पुरुषाङ्गनानाम् इति। चक्रे कृ धातोः आत्मनेपदरूपं। चक्रे चक्राते चक्रिरे चक्रिषे चक्राथे चक्रिध्वे चक्रे चक्रिवहे चक्रिमहे। अतः प्रथमपुरुष एकवचनं लिट् लकारे पदं पदे पदानि। पत्रविशेषकेषु पत्राणां विशेष एव विशेषकः पत्रविशेषकः तेषु पत्रविशेषकेषु इति सप्तमी बहुवचनान्तः। स्वार्थे कप्रत्ययः अस्ति
अत्र इति ज्ञातव्यम्। हिमव्यपायात्, हिमस्य व्यपायात् विशदाधराणां विगताः नीरुजाः अधराः ओष्ठाः यासाम्, एतत् सर्वं वयं दृष्टवन्तः एव। तपस्विनस्थाणुवणौकसस्ताम् आकालिकीं वीक्ष्य मधुप्रवृत्तिं प्रयत्नसंस्तम्भितविक्रियाणां कथञ्चिदीशा मनसा बभूवुः। तपस्विनस्थाणुवणौकसस्ताम् आकालिकीं वीक्ष्य मधुप्रवृत्तिं प्रयत्नसंस्तम्भितविक्रियाणां कथञ्चिदीशा मनसा बभूवुः। तपस्विनः स्थाणुवणौकसः ताम् आकालिकीं वीक्ष्य मधुप्रवृत्तिं प्रयत्नसंस्तम्भितविक्रियाणां कथञ्चित् ईशाः मनसा बभूवुः। स्थाणुवणौकसः तपस्विनः आकालिकीं तां मधुप्रवृत्तिं वीक्ष्य प्रयत्नसंस्तम्भितविक्रियाणां मनसां कथञ्चित् ईशाः बभूवुः इति अन्वयः। अर्थः कः? स्थाणुवने ये वसन्ति, अनेके मुनयः अपि तस्मिन् वने वसन्ति, न केवलं परमेश्वरः मात्रं तस्मिन् वने तपः चरति। वनम् इति चेत् तपस्विनः कुत्र वसन्ति भो? वनेषु खलु। अतः तस्मिन् स्थाणुः यत्र वने तिष्ठति तद् वनं स्थाणुवनं, परन्तु तस्मिन् स्थाणुवने स्थाणुः मात्रं न तिष्ठति, अनेके महर्षयः अथवा गृहस्थाश्रमं समाप्य वानप्रस्थाश्रमम् अनुष्ठातुम् आगताः अपि अनेके जनाः तत्र आगताः स्युः, दम्पतयः। अतः तादृशाः जनाः ये भवन्ति, ऋषितुल्याः ऋषयः वा स्थाणुवनौकसः तपस्विजनाः आकालिकीम् अकाले प्रवृत्तां तां मधुप्रवृत्तिं वसन्तस्य प्रवृत्तिं वसन्तस्य प्रभावं वीक्ष्य दृष्ट्वा प्रयत्न संस्तंभित विक्रियाणां प्रयत्नेन अत्यन्तं प्रयत्नं कुर्वन्ति। किमर्थं? संस्तंभयितुं, तत् प्रिवेण्ट् कर्तुं, निरोद्धुं। किं निरोद्धुं? विक्रियाणां, मनसि जायमानानां कामविकाराणां। यद्यपि ते तपस्विनः, ते कामं जिहित्वा जित्वा एव तपस्विनः जाताः, परन्तु अयं वसन्तः स्वस्य प्रभावेण किं करोति? तादृश तपस्विनां मनस्सु अपि कामम् उत्पादयितुं समर्थः जातः। अतः ते किं कुर्वन्ति? ಹೀಗೋ ಏನದಿದೆ ತಪಸ್ பண்ணிட்டு நேரத்தில் மனசுக்குள்ள ஏதோ கலக்கம் வருதே, ஐ am unable to control myself, I have to control myself with more efforts इति सः चिन्तयति। इदानीं ये तपस्विनः सामान्यतः त्यक्तकामाः भवन्ति, वीतरागाः भवन्ति, अपेतकामाः भवन्ति, तादृशाः अपि तपस्विनः इदानीं वसन्तस्य प्रभावेण मनसि सञ्जातकामाः सन्तः कथञ्चिदपि स्वस्य मनसाम् ईशाः कंट्रोल् कर्तुं समर्थाः बभूवुः। ते कंट्रोल् कर्तुं शक्ताः, परन्तु तेषां श्रमः जातः। अत एव कथञ्चित् इति पदस्य प्रयोगः अस्ति। दे somehow could able to control their mind from falling in kama pravritti. Had they been a little idle or not in total control of their senses, they would have fallen in love and they would have again entered into samsara. So somehow they could control their mind due to the influence of this madhu pravritti. अतः स्थाणुवनौकसः परमेश्वरः यस्मिन् वने तपः चरति तस्मिन् वने तिष्ठन्तः ये महर्षिजनाः तपस्विजनाः भवन्ति ते सर्वे आकालिकीं नाम इदानीं यावान् कालः मन्मथः वसन्तः अस्मिन् वने तिष्ठति तावान् कालः एव अयं प्रभावः भवति. The moment they withdraw from the forest, again the natural season will again start pervading over the entire forest. It is only a temporary, momentary happening. Only until the Parameshwara is trapped in love affair with Parvati. Only to that extent this
influence of the Manmatha and Vasanta will be there in the forest. The moment they had completed their job and the job is done, then again the situation will not remain same. It will again come back to the same Hemanta Ritu or Shishira Ritu. So Akalikim, Akale Pravrittam Tam Madhu Pravrittim Vikshya Prayatna Samstambhita Vikriyanam Atyantam Prayatnena Te Swasya Manovikarana Samstambhane Nirodhane Katanchit Ishaha Babhuhu Manasam Nirodhe Ishaha Samarthaha Babhuhu Ityartha Tapasvinaha Tapasvin Shabdaha Tapasvi Tapasvino Tapasvinaha Atra Prathama Vibhakti Bahuvachanam Sthanu Vanaukasaha Sthanu Vanam Katham Etat Bhavati Pashyantu Sthanoho Vanam Sthanu Vanam Tadeva Vokaha Vokaha Nama Vasasthanam place of dwelling Yesham Te Sthanu Vanaukasaha Shabda Katham Sthanu Vanaukaha Sthanu Vanaukasau Sthanu Vanaukasaha Sthanu Vanaukas Shabda Sakarantaha Pullingaha Prathama Vibhakti Bahuvachanantaha Sthanu Vanaukasaha Tam Satetaha Tam Tetaha Tachabdaha Dakarantaha Strilingaha Dutiya Vibhakti Ekavachanantaha Akalikim Samana Kalaha Adyantau Asyaha Iti Akalikim Adihi Nama Asya Madhoho Arambakalaha Pi Sayeva Antimakalaha Pi Sayeva Ekasminneva Kale Utpadya Vinashyati Natu Masadvayam Tishtati. Normally season will stay there for minimum 2 months. No? Shishir Rituhu Chet Shishir Rituhu will be dominating over the period time for 2 months. Vasanta Ritu Nalu 2 masam. Tarhi natural Ritu will last for 2 months. Whereas the temporary or momentary influence of this particular Ritu will last only for a few moments. The moment the job is done, next moment it will withdraw itself. Ataha Samana Kalaha Ekasminneva Kale Adischa Antascha Adyanto Samana Kalaha Adyanto Asyaha Nama Pravrti Madhu Pravrityehe Madhu Pravrityehe Nama Madhoho Pravrittihi Atyantam Akaliki Eva Bhavati temporary Bhavati. It's a temporary phenomenon, not a permanent one or long lasting one for more than 2 months. Tataha Akalikim Akaliki Akalikyau Akalikyah Akalikim Ikaranta Strilingaha Dutiya Vibhakti Ekavachanantaha Madhoho Pravrittihi Madhu Pravrittihi Tam Madhu Pravrittim Madhu Pravrittihi Ikaranta Strilingaha Dutiya Vibhakti Ekavachanantaha Prayatna Samstambhita Vikriyanam Prakrishtaha Yatnaha Prayatnaha Prayatnena Samstambhitaha Niruddhaha Vikriyaha Vikaraha Yesham Te Prayatna Samstambhita Vikriyaha Tesham Prayatna Samstambhita Vikriyanam Apo Prayatna Samstambhita Vikriyanam Vikaranam Kalu Ataha Pravikriyaha Prasna Samstambhita Vikriya Shabdaha Akarantaha Strilingaha Shashti Bahuvachanantaha Tasam Vikaranam Atha Vikriyanam Vikara Shabdaha Pullingaha Vikriya Shabdaha Strilingaha Atha Vikriya Shabdaha Atra Asti Atha Strilingaha Vikriyanam Kathanchit Kathanchit iti Avyayam Ishaha Isha Isho Ishaha Prasama Vibhakti Bahuvachanam Manasa Manaha Manasi Manamsi Manaha Manasi Manamsi Manasa Tritiya Bhakti Ekavachanam Manas Shabdaha Sakarantaha Napum Sakalingaha Babhuvuhu Samyak Jatameva Babhu Sattayam Ityatoho Liti Kartari Liti Prathama Purusha Bahuvachanam Babhuva Babhuvatuhu Babhuvuhu Babhuvitha Babhuvatuhu Babhuva Babhuva Babhuviva Babhuvima Iti Rupa Nama
तपस्विनः इति स्थाणुवनौकसः स्थाणोः वनम् ओकः नाम वासस्थानं येषां ते तपस्विनः तत्रत्या मुनयः समानकाले एव आद्यन्तौ अस्याः इति आकालिकीम् अकालभवत्वात् उत्पत्त्यनन्तरविनाशिनीम् इत्यर्थः आकालिकडाद्यन्तवचने इति समानकालात् इकट् प्रत्ययः प्रकृतेः आकालः आदेशश्च निपातितः एतत् व्याकरणविशेषः टिड्डान इति इत्यादिना तत्र ङी प्रत्ययः यथा इकट् प्रत्ययः भवति अतः टित्वात् टिड्ढानं द्वयस्य दग्नच् मात्रच् इति एक विशिष्टं सूत्रमस्ति स्त्रीप्रकरणे तेन ङीप् इति प्रत्ययः विधीयते स्त्रीलिङ्गे ताम् आकालिकीं टिड्डान् इत्यादि ङीप् केचित् अकालात् देहाध्यात्मादित्वात् भवार्थे ठक् इत्याहुः ठक् इक इत्यादिशः भवति आकालिक तत्रापि तदेव इकट् वा ठक् वा रूपं तु समानमेव भवति ताम् आकालिकी मधुप्रवृत्तिं वीक्ष्य प्रयत्नसंस्तम्भितविक्रियाणां प्रयत्नेन संस्तम्भितविक्रियाणां निरुद्धविकाराणां मनसां कथञ्चित् ईशाः नियन्तारो बभूवुः The ascetics living in the forest of Shiva, literally the immovable one, seeing the untimely manifestation of spring, could with difficulty be masters of their minds, whose perturbation was curbed with great effort. Beautiful shloka. Tam deshamaropita pushpajape ratidvitiye madane prapanne काष्ठागत स्नेह रसानुविद्धम द्वंद्वानि भावं क्रियया विवव्रुः तम देशम आरोपित पुष्पचापे रतिद्वितीये मदने प्रपन्ने काष्ठागत स्नेह रसानुविद्धम द्वंद्वानि भावं क्रियया विवव्रुः आरोपित पुष्पचापे रतिद्वितीये मदने तम देशम प्रपन्ने सति द्वंद्वानि काष्ठागत स्नेह रसानुविद्धं भावं क्रियया विवव्रुः आरोपित पुष्पचापे वयं पूर्वमेव दृष्टवन्तः मन्मथस्य चापः नाम विल् बो अतः तस्मिन् पुष्पाणि आरोपितानि भवन्ति कानि पुष्पाणि अरविन्दम् अशोकं चूतं नवमल्लिका नीलोत्पलम् इति पञ्चबाणाः भवन्ति तस्य इक्षुखण्डः एव चापः भवति तस्मिन् चापे पुष्पाणि एव बाणाः भवन्ति अतः आरोपित पुष्पचापे नाम मन्मथः इदानीं सिद्धः भवति स्वस्य बाणं पुष्पं चापे आरोप्य रेडी टु हिट रेडी टु किल इति सः अलर्ट रूपेण आगतः भवति आरोपित पुष्पचापे रतिद्वितीये तेन सह का भवति रतिः इति भवति वा पत्न्या सह अपि आगतवान् वसन्तः अपि अस्ति मन्मथः स्वपत्न्या सह मित्रेण वसन्तेन सह एवं त्रयः जनाः वनं प्रविष्टाः वा अतः रतिं द्वितीयतया स्वस्य सेकेंड पर्सन रूपेण रतिम् आनीय आगते मदने मन्मथे तम देशं प्रपन्ने सति when he entered into that forest in the area where Parameshwara is performing his tapasya sati saptami आरोपित पुष्पचापे रतिद्वितीये मदने एतत् सर्वं मदने इत्येतस्य विशेषणं कीदृशः मदनः आरोपित पुष्पचापः मदनः पुनः किं पुनः कीदृशः रतिद्वितीयः मदनः अतः आरोपित पुष्पचापे रतिद्वितीये मदने तम देशं प्रपन्ने सति मदने तम देशं प्रपन्ने सति यदा सः तं वनप्रदेशं प्रपन्नः आगतः तस्मिन् समये द्वन्द्वानि वने विद्यमानानि यानि यानि द्वन्द्वानि भवन्ति मृगद्वन्द्वं गजद्वन्द्वं अनन्तरं काकद्वन्द्वं पिकद्वन्द्वं कोकिलद्वन्द्वं सर्वत्रापि पैर रूपेण सर्वे जनाः तिष्ठन्ति अतः द्वन्द्वानि all the pairs living in this forest काष्ठागत स्नेह रसानुविद्धं काष्ठा नाम स्थितिः का स्थितिः शृङ्गारस्थितिः
काष्ठागत शृंगारस्थितिगत स्नेहरस शृंगार अवस्थां यदा अनुभवन्ति तदा मनसा स्नेहरसः कामरसः अत्यन्तम् उत्पद्यते। तेन रसेन अनुविद्धं भावं क्रियया स्वस्य हृद्गतं एमोशन् यः भावः भवति शृंगारभावः तं शृंगारभावं क्रियया थ्रू एक्शन्स् विवव्रुः दे एक्सिबिटेड दे विवव्रुः नाम ते विवरणं दत्तवन्तः। नाम द्वन्द्वानि कथं विवृण्वन्ति क्रियया विवृण्वन्ति। किं क्रियया विवृण्वन्ति? कामभावं शृंगारभावं। द मोमेंट दे आर ऑल इन्वोक्ड by kama vikara, obviously they started embracing each other and started loving their mates. All the separated jodis have come together. They started enjoying the moment by action or sharing their love between each other. अतः एवमस्ति आरोपित पुष्पचापे पुष्पाणि एव चापः पुष्पचापः आरोपितः पुष्पचापः येन सः आरोपित पुष्पचापः तस्मिन् आरोपित पुष्पचापे इति आरोपित पुष्पचाप शब्दः अकारान्तः पुल्लिङ्गः रामशब्दवत् सप्तमी एकवचनम्। एवं रतिः द्वितीया यस्य सः रतिद्वितीयः तस्मिन् पुल्लिङ्गशब्दस्य सप्तमी एकवचनम् अतिद्वितीये। मदने तं सः तौते तं तौतान् वयं जानीमः। तं देशं देशः देशौ देशाः आरोपितपुष्पचापे जस्ट वयं दृष्टवन्तः रतिद्वितीये। मदने मदनशब्दः मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः कंदर्पः दर्पकः अनङ्गः कामः पंचशरः स्मरः शम्बरारिः मनसजः कुसुमेषु एवं बहूनि नामानि मन्मथस्य अमरकोशे दृष्टानि। अतः मदने मन्मथे सप्तमी एकवचनं। प्रपन्ने प्रपद्यते इति प्रपन्नः तस्मिन् प्रपन्ने सप्तमी एकवचनं। प्रपन्नः प्रपन्नौ प्रपन्नः। काष्ठागत स्नेहरसानुविद्धं समस्तपदमस्ति। अत्र काष्ठां गतः स्नेहः एव रसः काष्ठागत स्नेहरसः। काष्ठां गतः स्नेहः एव रसः काष्ठागत स्नेहरसः। काष्ठागत स्नेहरसेन अनुविद्धः काष्ठागत स्नेहरसानुविद्धः काष्ठागत स्नेहरसानुविद्धः तं काष्ठागत स्नेहरसानुविद्धं। तर्हि काष्ठागत स्नेहरसानुविद्धः इति अकारान्त पुल्लिङ्गशब्दस्य द्वितीया विभक्ति एकवचनं। भावं भावशब्दस्य विशेषणम्। अतः भावशब्दः पुल्लिङ्गः। अतः काष्ठागत स्नेहरसानुविद्धः अपि पुल्लिङ्गः परं द्वितीया विभक्ति एकवचनान्तः। द्वन्द्वानि द्वन्द्वं द्वन्द्वे द्वन्द्वानि द्वन्द्वं द्वन्द्वे द्वन्द्वानि द्वन्द्वशब्दः अकारान्त नपुंसकलिङ्गः प्रथमा बहुवचनान्तः। भावं भावः अकारान्तः पुल्लिङ्गः भावं द्वितीया विभक्ति एकवचनान्तः। क्रियया क्रिया क्रिये क्रियाः अकारान्तः स्त्रीलिङ्गः तृतीया विभक्ति एकवचनान्तः। विवव्रुः वि उपसर्गपूर्वक वृङ् वर्णे इत्यस्मात् धातोः लिटि प्रथमपुरुष बहुवचनं। विवार विव्रतुः विव्रुः विवव्रुः न एवं अस्ति। तम इति आरोपित पुष्पचापे आरोपितम् अधिज्यं कृतं पुष्पचापं येन तस्मिन् रतिद्वितीये रतिर्द्वितीया यस्य तस्मिन् रतिसहाये मदने तं देशं स्थाण्वाश्रमं प्रपन्ने प्राप्ते सति द्वन्द्वानि स्थावराणि जङ्गमानि च। स्थावरं न असयाद पोरुळ जङ्गमं न असयुं पोरुळ। all the sentient and insentient beings or mobile and immobile beings have Mitsurani, all the pairs काष्ठागत स्नेह रसानुविद्धं। काष्ठा नाम अत्र उत्कर्षः उत्साहः। कुत्र उत्साहः? प्रेम्णः शृङ्गाररसस्य अभिभवे शृङ्गारस्य अभिव्यञ्जने उत्कर्षः। काष्ठोत्कर्षे स्थितौ दिशि इत्यमरः। ताम् उत्कृष्ट अवस्थां गतः यः स्नेहः इष्टसाधननिबन्धनः प्रेमापरनाम लव् इति कथ्यमाना ममताभिमानः
प्रेमा न प्रियता हार्दं प्रेम स्नेहः इत्यमरः स एव रसः तेन रसेन अनुविद्धं संपृक्तं भावं रत्याख्यं शृंगारभावं रतिः वा शृंगारभावं क्रियया कार्यभूतया चेष्टया they all indulged in sexual activities इत्यर्थः चेष्टया विवप्रुः प्रकटीचक्रुः they प्रकटीकृतवन्तः exhibited they all exhibited through action their idea whatever they experienced in their mind Shringara cheshtaha pravartanta all the Shringara based activities started happening in the forest when Madana reached that region with Rati and his companion and his flower bow strung all living things forming themselves into pairs manifested by their actions amorous feeling pervaded by the sentiment of love gone to excess. How beautifully the translator has put it in English also. Beautiful. Madhudvirepaha kusumaikapatre papau priyam swam anuvartamanaha shringeena cha sparshanimilitakshim mrigimakandugita krishnasaraha padachchedaha madhu dvirepaha kusumaikapatre papau priyam swam anuvartamanaha shringeena cha sparshanimilitakshim mrigim akanduyata krishnasaraha dvirepaha कुसुमैकपात्रे स्वां प्रियाम अनुवर्तमानः सन् मधुपपौ कृष्णसारश्च स्पर्शनिमीलिताक्षीं मृगीं शृंगेण अकण्डूयत पूर्वस्मिन् श्लोके द्वन्द्वानि भावं क्रियया विवव्रुः इत्युक्तम् all the pairs exhibited their emotions through actions इत्युक्तं खलु तत् कः कः किं किं द्वन्द्वं कीदृशं स्वस्य शृङ्गारभावं कीदृश्या क्रियया विवृणोति इत्येतत् उच्यते अत्र मधु द्विरेपः किं करोति वण्ड् बीस् all the bees what they did द्विरेपः नाम पश्यतु भ्रमर इति शब्दे थेनि वण्ड् इत्यर्थः तत्र भ्रमर इत्यत्र भ्र इत्यत्र एकः रेफः अस्ति मर इत्यत्र एकः रेफः अस्ति द्वौ रेफौ ரெண்டு ர என்கிற வர்ணம் இருக்கு அதனாலேயே द्विरेफः इति शब्दः अपि वण्डु इति इन्सेक्ट् एव निर्दिशति नाम बी इत्यर्थः अतः द्विरेफः भ्रमरः कुसुमैकपात्रे स्वां प्रियाम् अनुवर्तमानः मधुपपौ नार्मली द्विरेफः भ्रमरः पुष्पे उपविश्य मधु पिबन्ति या वण्ड् all the bees will sit on the flower and through their strings they will drink the honey there in the flower सः किं करोति एकस्मिन् एक कुसुमपात्रे ஒரே ஒரு பூ தான் இருக்குது ஒரு பூவில் ரெண்டு தேனியும் உட்காந்துண்டு ரெண்டும் தன்னுடைய ஸ்ட்ரிங்கை விட்டு மது குடிக்கிறது எப்படி லவர்ஸ் ஒரே தேங்காய் இளநீல இவனும் ஸ்ட்ரா போட்டுப்பான் அவனும் ஸ்ட்ரா போட்டுப்பான் போத் லவர்ஸ் வில் யூஸ் ஒன்லி சிங்கிள் tender coconut they will have their own straws until they will drink the tender coconut water we have seen it in cinema films dramas everywhere we find these people but this idea is not something very new that the film people have found this has been found by Kalidasa several centuries ago how he depicts the picture of a love in the canvas, larger canvas of the forest and how beautifully he captures that love that is exhibited by every being of the forest. द्विरेपः भ्रमरः कुसुमैकपात्रे एकस्मिन्नेव कुसुमे पुष्पे तदेव एकमेव पात्रं तस्मिन् कुसुमपात्रे यत् मधु वर्तते तत् मधु प्रियाम् अनुवर्तमानः प्रथमं प्रिया पिबति अनन्तरं सः पिबति वाट् एवर् इस् लेफ्ट् this male bee will drink first preference is given to the female bee pargo evlo lover irundaduna he will let the lover the female to have major share of the madhu available in the poo this flower so the anuvartamanaha madhupapau nama
ஃபஸ்ட்டு குடிக்கிறவா தான் நிறையா குடிப்பா. whoever drinks first will use more. The people who follow them will have only lesser portion, lesser quantity of anything. Okay, that is how priyam anuvartamanaha madhu dvirepa madhu papau. Evam krishna saraha, the deers, mangal, yeah, ஸ்பர்ஷ நிமீலிதாட்சி மிருகீம் ஸ்ருங்கேன அகுண்டூயத்த. ஆண்மான் கிட்ட வரும்போது பெண்மான்களுக்கு ஒரு வெக்கம் வந்துடுச்சு. அது என்ன பண்ணுறது? அது கிட்ட வந்து உரசறது கொம்பால. தி மேல் harinas, the deers, through their horns are doing scratching the female deer's body. Immediately the feelings were aroused in the female deers. So immediately what they did? They closed their eyes. The moment the sparsha was experienced, yada Krishna Saraha swasya shrungena swasya striyam patnim evam akanduyata, immediately uttarakshane taha striyaha mrugyaha நிமீலிதா அக்ஷீன நிமீலிதவத்யா. கண்ணு திறந்து பார்த்தா வெக்கம். They don't want to do it. So how much of love beautifully through words he exhibits Kalidasa. That's why Kalidasa is the king of poems. Ataha saha kim kritavan mrgim shringena akanduyata. இப்படி சொரிஞ்சு கொடுத்தான். Beautiful. मधु मधु मधुनी मधुनी मधु मधुनी मधुनी वयं जानीमः. उकारान्त नपुंसकलिङ्गः. द्विरेफः द्वौ रेफौ यस्मिन् शब्दे सः द्विरेफः. कुसुमैकपात्रे कुसुमैकपात्रं कुसुमैकपात्रे कुसुमैकपात्राणि. तत् कथं भवति? द्वौ रेफौ यस्य सः द्विरेफः अकारान्तः पुल्लिङ्गः. कुसुमम् एकं साधारणं पात्रं, कुसुममेव एकं साधारणं पात्रं, तस्मिन् कुसुमैकपात्रे. अनन्तरं निमीलिते अक्षिणी यस्याः सा निमीलिताक्षी, ताः निमीलिताक्ष्यः. स्पर्शेन निमीलिताक्षी स्पर्श निमीलिताक्षी, तां स्पर्श निमीलिताक्षीम्. अपो निमीलिताक्षी स्पर्श निमीलिताक्षी शब्दः ईकारान्त स्त्रीलिङ्गः. तां निमीलिताक्षी ईकारान्त स्त्रीलिङ्गः द्वितीया विभक्ति एकवचनान्तः. कृष्णश्चासौ सारश्च कृष्णसारः शबलः. अपो कुसुमैकपात्रे कुसुममेव एकपात्रम् एकं साधारणं पात्रं कुसुमैकपात्रं, तस्मिन् कुसुमैकपात्रे. कुसुमैकपात्र शब्दः अकारान्त नपुंसकलिङ्गः सप्तम एकवचनान्तः. पपौ इत्येतत् पाने धातुः. पिबति इति लट्लकारे रूपं, तत् पपौ पपतुः पपुः इति लिट्लकारे प्रथमपुरुषे एकवचनं. प्रियां प्रिया प्रिये प्रियाः प्रियां द्वितीया विभक्ति एकवचनान्तः. स्वां स्वशब्दः आकारान्तः स्त्रीलिङ्गः द्वितीया विभक्ति एकवचनान्तः. अनुवर्तमानः अनुपसर्गपूर्वक वृतुवर्तने इत्यस्मात् धातोः शानच् प्रत्ययः वर्तमानः अकारान्तः पुल्लिङ्गः प्रथमा विभक्ति एकवचनान्तः. शृङ्गेण शृङ्गं शृङ्गे शृङ्गाणि शृङ्गं शृङ्गे शृङ्गाणि. शृङ्गशब्दः अकारान्तः नपुंसकलिङ्गः. शृङ्गः इति पुल्लिङ्गेऽप्यस्ति. तृतीया विभक्ति एकवचनान्तः. च इति अव्ययं. स्पर्शनिमीलिताक्षी ईकारान्तः स्त्रीलिङ्गः द्वितीया विभक्ति एकवचनान्तः. मृगीं मृगी शब्दः ईकारान्तः स्त्रीलिङ्गः द्वितीया विभक्ति एकवचनान्तः. अकण्डूयत कण्डूयते इति धातोः कण्डू धातोः लङ्लकारे प्रथमपुरुषे एकवचनम् अकण्डूयत इति. कृष्णसारः रामशब्दवत् भवति. ताः चेष्टाः आह. मधु इत्यादिभिः चतुर्भिः मध्वति. द्वौ रेफौ वर्णविशेषो यस्य सः द्विरेफः भ्रमरः. पश्यतु तत्रैव अहं कथं द्वौ रेफौ स्तः इति निरूपितवान् अस्मि. भू प्लस् र प्लस् मु प्लस् र. उपचारात् तदर्थोपि द्विरेफः उच्यते. ततः कैयटः
शब्दधर्मेणापि अर्थस्य व्यपदेशो दृश्यते यथा अमरः शब्दस्य द्विरेफत्वात् द्विरेफो भ्रमरः इति कुसुमैकपात्रे कुसुमम् एव एकं साधारणं पात्रं तस्मिन् मधुमकरन्दं मधुमध्ये पुष्परसे इति विश्वः स्वां प्रियां भृङ्गीम् अनुवर्तमानः अनुसरन् पपौ तत् पीतशेषं पपौ सा पीत्वा यं शेषं त्यक्तवती तत् शेषम् अयं पुरुषः पपौ कृष्णत्सासु सारस्य कृष्णसारः शबलः ग्रे कलर् अपि भवति सः सः कृष्णमृगः वर्णो वर्णेन इति समासः स्पर्शनिमीलिताक्षीं स्पर्शेन स्पर्शसुखेन निमीलिताक्षीं मृगीं शृङ्गेण अकण्डूयत कर्षितवान् कण्डुवादिभ्यो यक् प्रत्ययः अकण्डूयत कण्डूय इति कर्तरि लङ्लकारः The male bee attentive to according to following his dear mate drank honey from the same flower bowl and the black antelope scratched with his horn his female who had closed her eyes through the pleasant sensation caused by the touch. ददौ रसात् पंकज रेणुगंधि गजाय गंडूष जलम करेणुः अर्धोपभुक्तेन विसेन जायां संभावयामास रथांग नामा. ददौ रसात् पंकज रेणुगंधि गजाय गंडूष जलम करेणुः अर्धोपभुक्तेन विसेन जायां संभावयामास रथांग नामा. रसात् शृंगार रसात् करेणुः गजः गजः नाम पुरुष गजः पंकज रेणुगंधि गंडूषजलम गजाय ददौ. करेणुः इति स्त्री गजः सॉरी रसात् शृंगार रसेन अभिभूता प्रेरिता करेणुः स्त्री गजः स्वस्य पंकज रेणुगंधि नाम जलाशयात् जलं पिबति तत्र पंकजम् अस्ति जले यदा तडागः भवति तडागे पंकजपुष्पाणि तामरै लोटस् इति उच्यते खलु तद् पंकजपुष्पं तत् उत्पाट्य तदपि पिबति नाम खादति तदा पंकजस्य रेणवः भवन्ति खलु पोलन्स् मकरन्दं तत् अत्यन्तं फ्राग्रेंट भवति अतः तत् फ्राग्रेन्स् अपि तत्र जले भवति अतः पंकजस्य रेणोः गन्धः तस्मिन् जले सम्मिलितः भवति सम्बद्धः भवति अतः तादृशं गण्डूषजलं मुखे गृहीत्वा यत् गण्डूषजलं यच्चल् तन्नि तत् गजाय ददौ. स्त्री गजः किं करोति जलं पिबति तत् जले कः गन्धः भवति पंकजस्य रेणोः गन्धः सम्मिश्रः भवति तादृश रेणुगंध सम्मिश्रं गंडूषजलं पुरुषगजाय ददौ. तस्य मुखे आ करोति मुखे नम एप्पडी ऊटी विडुवोमो यदा परस्परं प्रेम भावेन बद्धौ पुरुषस्त्रियौ स्वस्य उच्छिष्टं पुरुषस्य उच्छिष्टं करोति यदा लिप् लाक् कुर्वन्ति तदा स्वस्य उच्छिष्टं स्वस्य पार्ट्नर् यः भवति अथवा या भवति तस्याः मुखे तत् प्रेरयति परस्परम् उच्छिष्टस्य वितरणं कुरुतः यदा रतिचक्रे प्रवृत्ताः भवन्ति जनाः तदा यथा व्यवहरन्ति तथा मृगाः व्यवहरन्ति. अत्र स्त्री गजः करेणुः तत् गण्डूषजलं जलं पीत्वा तत् गण्डूषजलं यच्चल् जलं यदस्ति तत् सलैवा गजाय पुरुषगजाय ददाति. सः अत्यन्त आह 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 इति पुरुषगजः स्त्रीगजेन सम्भावितः सन् तत् पिबति. कथम् एतत् सर्वं जायते मधु वसन्तस्य प्रभावः एतत् सर्वं कारयति. एवं रथाङ्गनामा चक्रवाकपक्षी किं करोति आर्धोपभुक्तेन बिसेन बिसं नाम तामरै तण्ड् नाम पंकजपुष्पस्य यत् भवति अधः स्तंभरूपः भवति तत्र यः बिसः भवति नारावरं पात्रिकेण the fibers of the lotus flower whatever the stem that is available there the stem of lotus which consists of various fibers multiple fibers tat ardham bhuktva
अर्धोपभुक्तेन बिसेन जायां संभावयामास. He offered this to his consort, his wife. So चक्रवाक पक्षी, पुरुष चक्रवाक पक्षी अर्धं बिसं भुक्त्वा अर्धं भुक्त शेषं स्वस्य पत्नी जायायै ददाति इत्यर्थः. ददौ दादाने इत्यस्मात् धातोः लिट् लकारे ददौ ददतुः ददुः एकवचनं. रसात् रसः रसौ रसः पंचमी विभक्ति एकवचनं. पंकजरेणुगंधी, पंकजरेणुगंधी कथं भवति? पंकाति जातं पंकजं तस्य रेणुः पंकजरेणुः, तस्य पंकजरेणोः गन्धः अस्य अस्ति इति पंकजरेणुगन्धी. जलस्य विशेषणं खलु. अतः गन्धि गन्धिनी गन्धीनि, गन्धि गन्धिनी गन्धीनि इत्यर्थः. प्रथमपुरुष प्रथमा विभक्ति एकवचनं. गजाय रामाय गण्डूषजलं, गण्डूषञ्च तत् जलं गण्डूषजलं वा तदपि प्रथमा विभक्ति एकवचनं. जलं जले जलानि. करेणुः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः इव. अर्धोपभुक्तेन अर्धं यथा तथा उपभुक्तम् अर्धोपभुक्तं तेन अर्धोपभुक्तेन बिसेन इत्येतस्य विशेषणम्. अतः नपुंसकलिङ्गत्वात् एतदपि नपुंसकलिङ्गं. तृतीया विभक्ति बहु एकवचनं. बिसेन बिसं बिसे बिसानि बिसेन तृतीया विभक्ति एकवचनं. जायां जाया जाये जायाः द्वितीया विभक्ति एकवचनम्. आकारान्त स्त्रीलिङ्गशब्दः. संभावयामास सं उपसर्गपूर्वक भूधातोः निजन्ते संभावयति इत्येतस्य लिट् लकारे संभावयामास संभावयामासतुः संभावयामासुः इति रूपम्. अतः लिट् लकारस्य प्रथमपुरुष एकवचनं. रथाङ्गनामा, रथाङ्गं रथस्य अङ्गं रथाङ्गं नाम चक्रम् इत्यर्थः. रथाङ्गं चक्रं नाम यस्य सः रथाङ्गनामा. रथाङ्गनामा रथाङ्गनामानौ रथाङ्गनामानः इति. रथाङ्गनामन् शब्दः नकारान्तः पुल्लिङ्गः प्रथमा विभक्ति एकवचनान्तः. ददौ रसात् अतिरागात्, अतिराग नाम कामः, अतिरागात्. करेणुः नाम करिणी स्त्रीगजः. करेणुः इभ्याम् इभि नाम इभः पुल्लिङ्गः इभि स्त्रीलिङ्गः. नेभे इत्यवरः. पंकाति जायते इति पंकजं तस्य रेणुः पंकजरेणुः तस्य गन्धः अस्य अस्ति इति पंकजरेणुगन्धी. गण्डूषजलं मुखान्तर्धृतजलं, मुख्यस्य अन्तः धृतं जलं तत् गजाय ददौ. रथाङ्गनाम चक्रवाकः अर्धं यथा तथा उपभुक्तेन अर्धोपभुक्तेन अर्धजग्धेन பாதிக்கடித்த பிசேன கடிக்கப்பட்ட அந்த தாமரை தண்டின் மூலமாக ஜாயாம் பத்னிம் சம்பாவயாமாச ஸ்வஜக்தசேஷம் ததௌ. The female elephant through great love gave to the male the water held in her mouth fragrant with pollen dust of lotuses. The Chakravaka, literally having the name of the member of a chariot, flattered his hen by giving her lotus stalk half eaten by himself. गीतांतरेषु श्रमवारिलेशैः किंचित समुच्छ्वासित पत्रलेखं पुष्पासवाघूर्णित नेत्रशोभि प्रियामुखं किं पुरुषः चुचुम्बे. गीतांतरेषु श्रमवारिलेशैः किंचित समुच्छ्वासित पत्रलेखं पुष्पासवाघूर्णित नेत्रशोभि प्रियामुखं किं पुरुषः चुचुम्बे. किं पुरुषः गीतांतरेषु श्रमवारिलेशैः किंचित समुच्छ्वासित पत्रलेखं पुष्पासवाघूर्णित नेत्रशोभि प्रियामुखं चुचुम्बे. किं पुरुषः यथा किं पुरुषाङ्गनाः भवन्ति, किं पुरुषाः अपि भवन्ति खलु. ते तु देवानां स्तरे किञ्चित् निकृष्टाः भवति. ते गीतान्तरेषु सर्वत्र गीतं प्रचलति. गीतं गायन्ति, नृत्यन्ति, कोलाहलं कुर्वन्ति सर्वे वनवासिनः. तत्र एकैकस्य गीतस्य मध्ये गीतान्तरेषु अत्यन्तं सन्तोषेण गीतं गायन्ति, नृत्यं नृत्यन्ति. तदा सर्वत्रापि श्रमकारणेन स्वेदानाम् उद्गमः भवति इति पूर्वमेव उक्तं खलु. तेन श्रमवारिलेशैः
वारिणां जलानां स्वेदोद्गमानां स्वेदबिन्दूनां लेशैः किञ्चित् समुच्छ्वासितपत्रलेखं किञ्चित् विश्लिष्टविगलितपत्रलेखाः भवन्ति तेषां शरीरे तादृशं सत् पुष्पासवाघूर्णितनेत्रशोभि ते पुष्पासवं नाम पुष्पैः सम्पादितानाम् आसवानां मधुनां पानेन आघूर्णितनेत्र कण्णेल्ल जिवु जिवुनु सवदु पोयि किडक्कु तेषां किं पुरुषाणां पुष्पासवस्य नाम आसवं नाम मधु तस्य पानेन आघूर्णितनेत्रशोभि नेत्राणि सर्वाण्यपि तेषाम् ईषत् रक्तिमतां प्राप्तानि कण्णेल्ल जिवु जिवुनु all there they had developed reddish eyes due to the drink of the wine, red wine that they had taken, consumed. Due to that, all their eyes were now developed redness. Tadrisham Priyamukham. They all kissed their lovers, their mukham chuchumbe. They gave kisses to their wives. Okay. Geetantareshu. Geetanam antaram. Geetayoho antaram. Geetantaram. Teshu Geetantareshu. श्रमेण जातं वारी श्रमवारी तस्य लेशैः श्रमवारी लेशैः किंचित् ईशति समुच्छ्वासिताः विश्लेषिताः नाम डिसइंटीग्रेटेड पत्रलेखाः यस्य तत् पत्राणां लेखाः पत्रलेखाः गीतान्त किंचित् समुच्छ्वासित पत्रलेखं नाम नपुंसकलिङ्गं पुष्पाणाम् आसवः पुष्पासवः तेन पुष्पासवेन आघूर्णिताभ्याम उद्भ्रांताभ्याम नेत्राभ्याम शोभते इति पुष्पासवाघूर्णित नेत्रशोभि इदमपि नपुंसकलिङ्गं प्रियामुखस्य विशेषणं प्रियायाः मुखं प्रियामुखं किं पुरुषः चुचुम्बे गीतान्तराणि तेषु गीतान्तरेषु गीतान्तरम् अकारान्त नपुंसकलिङ्गशब्दः सप्तमी बहुवचनान्तः श्रमवारि लेशैः लेशः लेशैः तृतीया विभक्ति बहुवचनान्तः किंचित् समुच्छ्वासित पत्रलेखं नपुंसकलिङ्गः प्रथमा विभक्ति बहुवचनान्तः सारी एकवचनान्तः पुष्पासवाघूर्णित नेत्रशोभि शोभि शोभिनी शोभीनि प्रथमा विभक्ति एकवचनं प्रियायाः मुखं प्रियामुखं एतत् द्वितीया विभक्ति सारी द्वितीया विभक्ति एकवचनं किं पुरुषः रामशब्दवत् किं पुरुषः किं पुरुषो किं पुरुषः चुचुम्बे तदपि चुम्बधातोः लिटि प्रथमपुरुष एकवचनं चुम्बे चुम्बाते चुम्बिरे इति गीतान्तरेषु किं पुरुषः किन्नरः श्रमवारिलेशैः स्वेदोदबिन्दुभिः स्वेदेन उद्गत जलबिन्दुभिः किंचित् समुच्छ्वासित पत्रलेखं किंचित् ईशति समुच्छ्वासिताः विघटिताः विश्लेषिताः पत्रलेखाः यस्य तत् पुष्पासवाघूर्णित नेत्रशोभि पुष्पाणाम् आसवः मद्यं नाम वैन् पुष्पासवः पुष्पोद्भवं मद्यम् इत्यर्थः वसन्ते मधुकस्य सम्भवात् वसन्त ऋतुर्दा अदु कड़क्कुम पुष्पवासितम् इति केचित् तेन आघूर्णिताभ्याम् उद्भ्रान्ताभ्यां नेत्राभ्यां शोभते इति तथोक्तं प्रियामुखं गीतान्तरेषु ओव्वொரு பாட்டுக்கு நடுவில் in between the dance and songs गीतमध्येषु चुचुम्बे ते चुम्बनं दत्तवन्तः the Kim Purusha in the intervals of music kissed his beloved's face with the eyes attractive by rolling through intoxication caused by the floral wine and having its painting yet little disfigured, little loosened by the perspiration brought on by the exertion. Thank you for this opportunity. We will meet in the next session.